हरि ओं रुद्रलघुन्यास भागवन्धु ॐ त्रिम्बकैयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिवबन्धनान्नृत्योर्मुक्षी यमामृतात् ॐ नमो भगवते रुद्राय ॐ अथात्मानगं शिवात्मानगं श्रीरुद्ररूपं ध्यायेत् शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्कन्नागयज्ञोपवीतिनम् व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डल्वक्षसूत्राभ्यामन्वितं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामध्योदधारिणं वृषस्कन्धसमारूढमुमादेहार्धारिणम् अमृतेनाप्लुतं हृष्टं दिव्यभोगसमन्वितम् दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमौ सर्वव्यापिनमीशानं। सर्वौ व्यापिनमीशानं रुद्रौ एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् अथात्मनि ॐ प्रजनने ब्रह्मा तिष्ठतु पादयोर्विष्णुस्तिष्ठतु हस्तयोर्हरस्तिष्ठतु बाह्योरिन्द्रस्तिष्ठतु जठरे अग्निस्तिष्ठतु हृदये शिवस्तिष्ठतु कण्ठे वसवस्तिष्ठन्तु वक्त्रे सरस्वती तिष्ठतु नासिकयोर्वायुस्तिष्ठतु नयनयोश्चन्द्रादित्यौ तिष्ठेतां कर्णयोरश्विनौ तिष्ठेतां ललाटे रुद्रास्तिष्ठन्तु मूर्ध्दित्यास्तिष्ठन्तु शिरसि महादेवस्तिष्ठतु शिखायां वामदेवस्तिष्ठतु पृष्ठे पिनाकी तिष्ठतु पुरतः शूली तिष्ठतु पार्श्वयो शिवा शङ्करौ तिष्ठेतां सर्वतो वायुस्तिष्ठतु ततो बहिः सर्वतोग्निर्ज्वालामाला परिवृतास्तिष्ठन्तु सर्वेष्वङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु मागं रक्षन्तु यजमानगुं रक्षन्तु सर्वे जनाञ्च रक्षन्तु अग्निर्मे वाचिश्रितः वाहृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि वायुर्मे प्राणेश्रितः प्राणो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि सूर्यो मे चक्षुषिश्रिता चक्षुर्द हृदय मयी अहमते अमृत ब्रह्मणि चन्द्रमा मे मनसिष्ट्रितः मनोहृदये हृदयं मयि अहमृते ए अमृतं ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रघं हृदये हृदयं मयि अहमृते ए अमृतं ब्रह्मणि आपो मे रेतसिष्ट्रिताः रेतो हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ओषधि मे लोमसुश्रिताः लोमानि हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि इन्द्रो मे बले ए श्रितः बल्लगुं हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पर्जन्यो मे मूर्धिश्रितः मूर्धा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि ईशानो मे मन्योष्टितः मन्युर्हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि आत्मा आत्मनिश्रितः आत्मा हृदये हृदयं मयि अहमृते अमृतं ब्रह्मणि पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकुतमागात् वैश्वानरो रश्मिभिर्वा वृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः एवं यथा लिङ्गमङ्गानि संवृज्य अथै अभ्यर्चा आत्मानं प्रत्याराधयेत् आराधितो मनुष्यैस्त्वं सिद्धैर्देवासुरादिभिः आराधयामि भक्त्या त्वां मां महेश्वरा आत्वा आवहन्तु हरयः स चेतसश्वेतैरश्वैः सह के एतुमद्भिः वातारैर्बलवद्भिर्मनोजवैरायाहि शीघ्रं मम हव्याय शर्वो ईशानमावाहयामि इत्यावाख्या